पूर्वस्माभिः दृष्टमासीत् अत्र कथं दुर्योधनः सामदान उपायौ प्रयुक्ते इति अस्माभिः दृष्टं। निरत्यं सामन दानवर्जितं भूरिदानं विरहय्य सत्क्रियां प्रवर्तते तस्य विशेषशालिनी गुणानुरोधेन विनाशसत्क्रिया इति अस्माभिः दृष्टमासीत्। अग्रे दण्डप्रकारः उच्यते। अथ दण्डप्रकारमाह कविः वसूनिवाञ्छन्न वशी न मन्युना वसूनिवाञ्छन्न वशी न मन्युना वसूनिवाञ्छन्न वशी न मन्युना स्वधर्म इत्येव निवृत्तकारणः स्वधर्म इत्येव निवृत्तकारणः स्वधर्म इत्येव निवृत्तकारणः गुरूपदिष्टेन रिपौ सुतेऽपि वा गुरूपदिष्टेन रिपौ सुतेऽपि वा गुरूपदिष्टेन रिपौ सुतेऽपि वा निहन्ति दण्डेन सधर्म विप्लवम् निहन्ति दण्डेन सधर्म विप्लवम् निहन्ति दण्डेन सधर्म विप्लवम् पदच्छेदन्तु वसूनि वाञ्छन्न न वशी न मन्युना स्वधर्मः एव निवृत्तकारणः गुरूपदिष्टेन रिपौ सुते अपि वा निहन्ति दण्डेन स धर्म विप्लवम् सः धर्म विप्लवम् सः धर्म विप्लवम् दण्डेन निहन्ति सः वसूनि वाञ्छन् न वशी न मन्युना स्वधर्मः इत्येव निवृत्तकारणः गुरुपदिष्टेन रिपौ सुतेऽपि वा निहन्ति निहन्ति इति क्रियापदमस्ति। निहन्ति कः निहन्ति वदतु। सः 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 निहन्ति। सः इत्यनेन कः सूच्यते? दुर्योधनः। दुर्योधनः सः निहन्ति। दुर्योधनः सः किं निहन्ति? निहन्ति नाम वारयति इत्यर्थः। धर्मविप्लवं निहन्ति। धर्मविप्लवं धर्मक्षतिं धर्मक्षतिं धर्मच्युतिं धर्मच्युतत्वं धर्मक्षतत्वं धर्मलोपः धर्मध्वंसः धर्म अत्ययः इति वा वयं वक्तुं शक्नुमः। सः धर्मविप्लवं निहन्ति इत्येव आपरेटिव् वाक्यमस्ति। सः इत्यस्य अत्र विशेषणानि कानि कानि पश्यतु। वाञ्छन्न वशी निवृत्तकारणः तावदेव। अस्तु वशी वशी नाम कः? नियतेन्द्रियः वशी इत्युच्यते। निगृहीतेन्द्रियः वशी इत्युच्यते। सः नियतेन्द्रियः सन् वशी भूत्वा न वाञ्छन् किं कुर्वन्? न वाञ्छन्। किं न वाञ्छन्? वसूनि न वाञ्छन्। वसूनि नाम धनमित्यर्थः। अत्र दण्डप्रकारमाः इति दण्डविषये दण्डाः कीदृशाः भवितुमर्हन्ति? दण्डाः धनदण्डः भवितुमर्हति, वधदण्डः भवितुमर्हति, पीडादण्डः भवितुमर्हति, गर्हणदण्डः भवितुमर्हति, निर्वासदण्डः विवासदण्डः भवितुमर्हति। दण्डनः किं प्रकाराः दण्डाः विद्यन्ते इति पृष्टे कस्य शिरच्छेदं कर्तुं शक्नुमः। दण्डः नाम punishment. Punishment can be capital punishment, can be exile or banishment. देशात् बहिष्करणं, नगरात् बहिष्करणम् इति दण्डः भवितुमर्हति। गर्हणं भवितुं, गर्हणं नाम सेन्सर् भवितुमर्हति, कारागृहवासः भवितुमर्हति, पेनल्टी भवितुं, धनदण्डः भवितुमर्हति, पेनल्टी भवितुं, पे 15,000 rupees and become free। यथा ट्राफिक् नियमानाम् उल्लङ्घनं यत्र भवति तत्र दण्डः पेनल्टी एव भवति किल। धनदण्डः भवति। धनदण्डः अपि उपायः। धनदण्डेनापि राज्यपालः भूपालः धनं सङ्ग्रहीतुं प्रयतते। यत्र करोल्लङ्घनं भवति, ट्याक्स् इवेशन् यत्र भवति तत्र किं क्रियते? तत्र तु पेनल्टी दण्डः धनदण्डः एव भवति। बहुषु विषयेषु सर्वकाराः धनदण्डमेव संस्तुवन्ति। धनदण्डं निदानं भवति ऐश्वर्यसङ्ग्रहणार्थं, धनसङ्ग्रहणार्थं, कोशवर्धनार्थम् उपायः भवति इति कृत्वा धनदण्डः उपायः। परन्तु सः तु वशी नियतेन्द्रियः सः इति कृत्वा तस्य ऐश्वर्ये तस्य आसक्तिः नास्ति। एतादृशदण्डद्वारा वसूनि
सङ्गृहीतुं तस्य इच्छा एव नास्ति इति कृत्वा वसूनि न वाञ्छन् वशी सः वसूनि न वाञ्छन् अग्रे किं भवितुमर्हति न मन्युना दण्डं मन्युना न दीयते तेन मन्युना नाम प्रतिक्रियां प्रतिविधानं न्यस्तुं न इच्छति तस्य पूर्वशास्त्रम् आसीत् केनचित् सः पूर्वशास्त्रम् आसीत् तेन क्रोधेन तेन द्रोहेण सः दण्डं कर्तुं शक्नोति किल पर्सनल वेंडेटा इति वा पर्सनल वेंडेटा निजक्रोधेन निजमन्युना सः वशी इति कारणेन मन्युर्न भवति तस्य तादृश पक्षपातत्वं न भवति इति कृत्वा नैव मन्युना दण्डेन इति नैव वसूनि वाञ्छन् सः दण्डेन निहन्ति वशी सः न मन्युना न वसूनि वाञ्छन् परन्तु स्वधर्मः इत्येव दण्डनीतिः मम धर्मः राजधर्मः क्षत्रियधर्मः इति कृत्वा निवृत्तकारणः अन्यकारणो नास्ति वसुवाञ्छा कारणं नास्ति मन्युः कारणं नास्ति एवं निवृत्तकारणः सन् वशी सः स्वधर्मः इत्येव गुरूपदिष्टेन गुरूपदिष्टप्रकारेण दण्डेन गुरूपदिष्टेन नाम मध्यस्थः यः वदति यः संस्तौति मध्यस्थः नाम जड्ज् संस्तुतिं करोति तमेव दण्डं राजा दुर्योधनः ददाति प्रयच्छति इत्यर्थः सः धर्मविप्लवं दण्डेन केन दण्डेन गुरूपदिष्टेन दण्डेन अत्र गुरुशब्दस्य अर्थद्वयं भवितुमर्हति अत्र गुरुशब्दः जड्ज् मध्यस्थः इत्यपि भवितुमर्हति गुरुशब्दः मन्वादि स्मृतिकारैः उपदिष्टेन दण्डेन नो चेत् मध्यस्थभूत गुरुणा उपदिष्टेन दण्डेन निहन्ति धर्मविप्लवं निहन्ति रिपौ सुतेव सः दण्ड्यः रिपुः स्यात् सुतः एव स्यात् निजबन्धुरेव स्यात् तत्र पक्षपातं न दर्शयति इति कृत्वा सः वशी वसूनि न वाञ्छन् न च मन्युना निवृत्तकारणः सन् स्वधर्मः इत्येव गुरूपदिष्टेन दण्डेन रिपौ सुतेवा स्थितं धर्मविप्लवं धर्मक्षतित्वं धर्मच्युतिं धर्मच्युतत्वं वा निहन्ति वशी सः दुर्योधनः वसूनि धनानि वाञ्छन् न लोभात् न इत्यर्थः वसुतो ये धने मणौ इति वैजयन्ति निहन्ति इति शेषः तथा मन्युना कोपेन न च मन्युर्दैन्ये क्रतौ क्रुधि इत्यमरः धर्मशास्त्रानुसारेण क्रोधलोभविवर्जितः इति स्मरणादित्यर्थः इति धर्मशास्त्रवचनं किन्तु निवृत्तकारणः निवृत्तलोभादिनिमित्तः सन् स्वधर्मः इत्येव स्वस्य राज्ञः सतः मम अयं धर्मः मम इदं कर्तव्यम् इत्यस्मादेव हेतोः इत्यर्थः अदण्ड्यां दण्डयन् राजा दण्ड्यांश्चैव अपि अदण्डयन् अयसो महदाप्नोति नरकं चैव गच्छति इति स्मरणादिति भावः एतद्वचनं वयं रघुवंशेऽपि प्रथमसर्गे पठितवन्तः मल्लिनाथस्य व्याख्यायां यथा दिलीपस्य पालनशैलीं प्रति तत्र श्लोकः आसीत् तत्र अदण्ड्यान् दण्डयन् राजा दण्ड्यांश्चैवाप्यदण्डयन् अयसो महदाप्नोति नरकं चैव गच्छति इति मनुस्मृतिः इति स्मरणादिति भावः गुरूपदिष्टेन प्राङ् विवाकोपदिष्टेन प्राङ् विवाकः नाम पूर्व अमात्यैः इत्यर्थः धर्मशास्त्रं पुरस्कृत्य प्राङ् विवाकमते स्थितः प्राङ् विवाकमते स्थितः समाहितमतिः पश्येत् व्यवहारान् अनुक्रमात् इति नारदस्मरणात् दण्डेन दमेन शिक्षयेत् इत्यर्थः रिपौ सुतेऽपि वा स्थितमिति शेषः एतेन अस्य समदर्शित्वम् उक्तं धर्मविप्लवं धर्मव्यतिक्रमम् अधर्ममिति निहन्ति निवारयति दुष्टः एव अस्य शत्रुः शिष्टः एव बन्धुः न तु सम्बन्धनिबन्धनः पक्षपातः अस्ति इत्यर्थः अत्र दुष्टः एव अस्य शत्रुः शिष्टः एव बन्धुः इति
इदमपि वचनम् अस्माभिः रघुवंशस्य प्रथमसर्गे पठितमासीत्। तत्र दिलीपस्य कः बन्धुः इत्युक्ते दुष्टः यः शिष्टाचारः, शिष्टाचारप्रवृत्तिः यस्य, सः तस्य रिपुः चेत् स बन्धुः एव, स प्रियः आसीत् इति अस्माभिः दृष्टमासीत्। वसूनि वाञ्छन् न वशीनमञ्जुना स्वधर्म इत्येव विरुद्धकारणः गुरुपदिष्टेन निहन्ति दण्डेन स धर्मविप्लवम्। तात्पर्यार्थः अस्मिन् श्लोके राज्ञः दुर्योधनस्य दण्डनीतिः प्रशंसिता। सः दुर्योधनः दण्डनीतेः प्रयोगे कुशलः, स्वयं जितेन्द्रियः, अतः शत्रुं सुतम् उभयं समं पश्यति। एवं सः दण्डनीतेः समुचितप्रयोगेण धर्मस्य विप्लवं निवारयन् धर्मं रक्षति। प्रजाजनं प्रति तस्य दृष्टिः पक्षपातरहिता विद्यते। धनलोभेन अथवा क्रोधेन सः कदापि कमपि न दण्डयति, अपि तु धर्मः रक्षितव्यः मया इति भावनया सः अपराधिनः दण्डयति, न तु कदापि निर्दोषान् सज्जनान्। निवृत्तकारणः, निवृत्तानि कारणानि यस्मात् सः निवृत्तकारणः गुरुना उपदिष्टः, तेन गुरुपदिष्टेन धर्मविप्लवं, धर्मस्य विप्लवः, धर्मविप्लवः तं धर्मविप्लवं निहन्ति। निहन् धातोः प्रथमपुरुषैकवचने रूपम्, एकवचने निहन्ति, हन्ति, हतः, घ्नन्ति इति रूपाणि। वशी वस् धातोः इन् प्रत्यये परे, इन् प्रत्यये प्रथमैकवचने रूपम्। वशी इति धातुः, तत्र इन् प्रत्ययः कृत्प्रत्ययः, न तु तत्पुरुष तद्धितप्रत्ययः। इन् प्रत्ययः णिनि, ताच्छील्ये णिनि इति सूत्रम्, ताच्छील्ये णिनि इति सूत्रम्। वस् धातुः वाञ्छन् न, सुते अपि, प्रयोगपरिवर्तनसमये अलङ्कारः प्रत्यनुप्रास अलङ्कारः। अत्र व्यञ्जनस्य तकारस्य असकृत् आवृत्तिः तत्र हेतुः, प्रत्यनुप्रासः। कारणं हेतुर्ना कारणं बीजं निदानं तु अधिकारणम् इत्यमरः। वसूनि वाञ्छन्न वशी न मन्युना, न न न न इत्यस्य स्वधर्म इत्येव निवृत्तकारणः। वसूनि वकारः अपि, वकारस्य तत्र बाहुल्यं दृश्यते, नकारस्य अपि दृश्यते इत्येव, वृत्त्यनुप्रासः इति अस्ति। अस्तु।